सप्तऋषीकृत श्री वेंकटेश्वर शरणागति स्तोत्रम् शेषाचलं समासाद्य कश्यपाध्यामगर्षयः वेंकटेशं रमानाथं शरणं प्रापुरञ्जसा कलिसन्तारकं मुख्यं स्तोत्रमेतं जपेन्नरः सप्तर्षिवाक्प्रसादेन विष्णुस्तस्मै प्रसीदति। कश्यप उवाच कादिह्रीमन्तविद्यायाः प्राप्यैव परदेवता कलौ श्रीवेङ्कटेशाख्यातामहं शरणं भजे। अत्रिरुवाच अकारादिक्षकारान्तवर्णैर्यः प्रतिपाद्यते कलौ स वेङ्कटेशाख्यः शरणं मे रमापतिः। भरद्वाज उवाच भगवान् भार्गवीकान्तो भक्ताभीप्सितदायकः भक्तस्य वेङ्कटेशाख्यो भरद्वाजस्य मे गतिः। विश्वामित्र उवाच विराट् विष्णुर्विधाता च विश्वविज्ञानविग्रहः विश्वामित्रस्य शरणं वेङ्कटेशो विभुः सदा। गौतम उवाच गौर्गौरीश प्रियो नित्यं गोविन्दो गोपतिर्विभुः शरणं गौतमस्यास्तु वेङ्कटाद्रिशिरोमणिः। जमदग्निरुवाच जगत्कर्ता जगद्भर्ता जगद्धर्ता जगन्मयः जमदग्नेः प्रपन्नस्य जीवेशो वेङ्कटेश्वरः। वसिष्ठ उवाच वस्तुविज्ञानमात्रं यत् निर्विशेषं सुखं च सत् तद्ब्रह्मैवागमस्मीति वेङ्कटेशं भजे सदा। सप्तर्षिरचितं स्तोत्रं सर्वदा यः पठेन्नरः सोऽभयं प्राप्नुयात् सत्यं सर्वत्र विजयी भवेत्। इति सप्तर्षिभिः कृतं श्री वेङ्कटेश्वर शरणागति स्तोत्रं सम्पूर्णम्।